ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः त्रयोदशोऽध्यायः। श्रीशुक उवाच निशम्य वाचं वदतो मुनेः पुण्यतमां नृप भूयः पप्रच्छ कौरव्यो वासुदेवकथाद्रतः। विदुर उवाच स वै स्वायंभुवः सम्राट् प्रियः पुत्रः स्वयंभुवः प्रतिलभ्यः प्रियां पत्नीं किं चकार ततो मुने चरितं तस्य राजर्षिरादिराजस्य सत्तम ब्रूहि मे श्रद्दधानाय विश्वक्सेनाश्रयो यसौ श्रुतस्य पुंसां शुचिरश्रमस्य नन्वञ्जसा सूरिभिरीडितोऽर्थः यत्तद्गुणानुश्रवणं मुकुन्द पादारविन्दं हृदयेषु येषां। श्रीशुक उवाच इति ब्रुवाणं विदुरं विनीतं सहस्रशीर्ष्ण चरणोपधानं प्रहष्टरोमा भगवत्कथायां प्रणीयमानो मुनिरभ्यचष्ट। मैत्रेय उवाच यदा स्वभार्यया साकं जातः स्वायंभुवो मनुः प्राञ्जलिः प्रणतश्चेदं वेदगर्वमभाषत। त्वमेकः सर्वभूतानां जन्मकृद्भृत्तिदः पिता अथापि नः प्रजानां ते शुश्रूषा केन वा भवेत्। तद्विदेहि नमस्तुभ्यं कर्मस्वीड्यात्मशक्तिषु यत्कृत्वेह यशो विश्वक् अमुत्र च भवेद्गति। ब्रह्मोवाच प्रीतस्तुभ्यमहं तात स्वस्ति सत्स्ताद्वाचितीश्वर यन्निर्व्यलीकेन हृदा शाधिमेत्यात्मनार्पितम् एतावत्यात्मजैर्वीर कार्याय पचितिर्गुरौः शक्त्या प्रमत्तैर्गृह्येत सादरं गतमत्सरैः। स त्वमस्यामपत्यानि सदृशान्यात्मनो गुणैः उत्पाद्य शासधर्मेण गां यज्ञैः पुरुषं यज परं शुश्रूषणं मह्यं स्यात् प्रजारक्षया नृप भगवास्ते प्रजाभर्तुर्हृषीकेशो नु तुष्यति। येषां न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां श्रमो यपार्थाय यदात्मानादृतः स्वयं। मनुरुवाच आदेशेऽहं भगवतो वर्तेतयामि वसूदन स्थानं त्विहानुजानीहि प्रजानां मम च प्रभो। यदोकः सर्वसत्त्वानां महीमग्नामहाम्बसि अस्या उद्धरणे यत्नो देवदेव्या विधीयताम्। मैत्रेय उवाच परमेष्ठी त्वपां मध्ये तथा सन्नामवेच्यगां कथमेनां समुन्नेस्य इति दद्यौ धिया चिरम्। सृजतो मे क्षितिर्वार्भिः प्लाव्यमाना रसां गता अथात्र किमनुष्ठेयम् अस्माभिः सर्गयोजितैः यस्याहं हृदयादाशं स ईशो विदधातु मे। इत्यभिध्यायतो नाशा विवरात् सहसा नघ वराहतो को निरगाद् अङ्गुष्ठपरिमाणकः तस्याभिपश्यतः खस्तः क्षणेन किल भारत गजमात्रः प्रबभ्रदे तदद्भुतमभून्महत्। मरीचिप्रमुखैर्विप्रैः कुमारैर्मनुना सह दृष्ट्वा तत्सौकरं रूपं तर्कयामास चित्रधा
किमेतत् शौकरव्याजं सत्त्वं दिव्यमवस्थितम् अहो बताश्चर्यमिदं नाशायामे विनिसृतम् दृष्टोऽङ्गुष्ठशिरोमात्र क्षणाद्गण्डशिलाशमः अपेष्विद्भगवानेश यज्ञो मे खेदयन्मनः इति मीमांसतस्तस्य ब्रह्मणः सह सूनिभिः भगवान् यज्ञपुरुषो जगर्जागेन्द्रसन्निभः ब्रह्माणं हर्षयामास हरिस्तांश्च द्विजोत्तमान् स्वगर्जितेन ककुभः प्रतेस्वनयता विभुः निशम्यते घर्घरितं स्वखेद क्षयिष्णुमायामयसूकरस्य जनस्तपः सत्यनिवासिनस्ते त्रिभिः पवित्रैर्मुनयो गृह्णन् स्म तेषां शतां वेदवितान् मूर्तिः ब्रह्मावधार्यात्मगुणानुवादं विनद्य भूयो विबुधोदयाय गजेन्द्रलीलो जलमाविवेश उच्छप्तवालः कचरः कठोरः सटाविधुन्वन् खररोमसत्त्वक् खुराहताभ्रः सितदंष्ट इच्छा ज्योतिर्बभासे भगवान् महीद्रः घ्राणेन पृथिव्याः प्रदभीं विजृङ्घ्रन् क्रोडापदेशः स्वयमध्वराङ्गः करालद्रष्टोऽप्यकरालद्रघ्व्याम् उद्वीच्य विप्रान् गृणतो विशत्कम् स वज्रकूटाङ्गनिपातवेग विशीर्णकुक्षिः स्तनयन्नुदन्वान् उत्सृष्टदीर्घोर्विभुजैरिवार्त शुक्रोशयज्ञेश्वर पाहि मेति खुरैच्छुरप्रैर्दरयस्तदाप उत्पारपारं त्रिपरूरशायां ददर्श गां तत्र शशोऽप्सुरग्रे यां जीवधानीं स्वयमभ्यधत्त पातालमूलेश्वरभोगसंहतौ विन्यस्य पादौ पृथिवीं च बिभ्रतः यस्योपमानो न बभूव सोच्युतो ममास्तु माङ्गल्यविवृद्धये हरिः स्वद्रष्टयोद्धृत्य महीं निमग्नां स उत्थितः संरुरुचेरशायः तत्रापि दैत्यं गदया पतन्तं शुनाभसन्दीपिततीव्रमन्युः जघानरुन्धानमसह्य विक्रमं सलीलयेभं मृगराडिवाम्भसि तद्रक्तपङ्काङ्कितगण्डतुण्डो यथा गजेन्द्रो जगतीं बिभिन्दन् तमालनीलं सितदन्तकोट्याच्मामोच्चिपन्तं गजलीलयाङ्ग प्रज्ञाय बद्धाञ्जलयोनुवाकैः विरिञ्चि मुख्या उपतस्तुरीशम् ऋषयः ऊचुः जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणसूकराय ते रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचिबर्हिरोम स्वाज्यं दृशित्वङ्घ्रिषु चातुर्होत्रम् स्त्रक्तुण्ड आसीत् स्रुवैसनाशयोरिडोदरे चमसाः कर्णरन्ध्रे प्रासेत्रमास्ये गृशने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रं दीक्षानुजन्मोपशदः शिरोधरं
त्वं प्रायणीयो दयनीयदृष्टः जिह्व्या प्रवर्यस्तव शीर्षकं क्रतुः सभ्यावशध्यं चितयोशवो हि ते सोमस्तुरेत सवनान्यवस्थिति संस्था विभेदास्तव देवधातवः सत्राणि शर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञ क्रतुरेष्टिबन्धनः नमो नमस्ते किल मंत्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्या गुरुवे नमो नमः दष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभूषभूधरा यथा वनानि सरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च शौकरं भूमण्डलेनाथ दत्ता धृतेन ते चकास्ते शृङ्गोढघनेन भूयशा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधः कः श्रद्धधीतान्यतमस्तव प्रभो रसां गतायाः भुवयोद्विवर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयम् विधुन्वता वेदमयं निजं वपुः जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिः विमृज्यमाना वृषमीसपावितः स वै बत भ्रष्टमतेस्तवैषते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विदेहिशं मैत्रेय उवाच इत्युपस्थीयमानस्तैः मुनिभिर्ब्रह्मवादिभिः सलिले स्वकुराक्रान्त उपाधत्तावितावनिं स इत्थं भगवानुर्वीं विश्वक्सेनः प्रजापतिः रसाया लीलयोन्नीताम् अपशून्यस्य ययौ हरिः य एवमेतां हरिमेधशो हरे कथां सुभद्रां कथनीयमायिनः शृण्वीत भक्त्या श्रवयेत वोषतीं जनार्दनोष्या सुहृदि प्रसीदति तस्मिन् प्रसन्ने सकलाशिषां प्रभौ किं दुर्लभं ताभिरलं लवात्मभिः अनन्यदृष्ट्या भजतां गुहाशयः स्वयं विधत्ते स्वगतिं परः पराम् को नाम लोके पुरुषार्थसारवित् पुरा कथानां भगवत्कथासुधाम् आपीयकरणाञ्जलिभिर्भवापहाम् अहो विरज्येत विना नरेतरम्। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे वराहप्रादुर्भावानुवर्णने त्रयोदशोत्सवः श्रीकृष्णार्पणमस्तु। ओं नमो भगवते वासुदेवाय। हरि ओं तत्सत्।